ॐ गङ्गणपतये नमः नमस्कार आधुवर निमित्तानि श्रीगणेश अष्टकसा पाठ अवश्य करावा चला कुर्या ज्ञानार्थवाचको गश्च निर्वाणवाचकः तयोरिषं परम ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दप्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहं दीनार्तवाचको हेश्वरम्बः पालकवाचकः पालकं दीनलोकानां हिरम्बं प्रणमाम्यहं विपत्तिवाचको विघ्नो नायकाखण्डनार्तकः विपत्खण्डनकारन्तं प्रममे विघ्ननायकं विष्णुदत्तेश्च नैवेद्यैर्यस्य लम्बं पुरोदरं पित्रा दत्तेश्च विविधैर्वन्दे लम्बोदरञ्चतं शूर्पकारो च यत्कर्णो विघ्नवारणकारकौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहं विष्णुप्रसादं मुनीना दत्तं यन्मूनिपुष्पकं यद्गजेन्द्रमुखं कान्तं गजवत्रं नमाम्यहं गुहस्याग्रे च जातोऽयमार्वीभूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितं एतन्नामाष्टकं दुर्गे नानाशक्तियुतं परं पुत्रस्य पश्य वेदे च तदा कोपं कुरु हे स्तोत्रं नामर्थसंयुतं शुभं त्रिसन्ध्यं यः पठे नित्यं स सुखी सर्वतो जयै